11th shloka. वटुर्वा गेही वा यतिरपि जटी वा तदितरो। Full line. वटुर्वा गेही वा कॉमा यतिरपि जटी वा तदितरो। वटुर्वा गेही वा यतिरपि जटी वा तदितरो। नरो वा यः कश्चित् भवतु भव किं तेन भवति। Full line. नरो वा यः कश्चित् कॉमा भवतु भव किं तेन भवति। नरो वा यः कश्चित् भवतु भव किं तेन भवति। यदीयं हृत्पद्मं यदि भवदधीनं पशुपते। Full line. यदीयं हृत्पद्मं यदि भवदधीनं पशुपते। Fourth line. तदीयस्त्वं शम्भो भवसि भवभारं च वहसि। Full line. तदीयस्त्वं शम्भो कॉमा भवसि भवभारं च वहसि। तदीयस्त्वं शम्भो भवसि भवभारं च वहसि। With tune. वटुर्वा गेही वा यतिरपि जटी वा तदितरो। नरो वा यः कश्चित् भवतु भव किं तेन भवति। यदीयं हृत्पद्मं यदि भवदधीनं पशुपते। तदीयस्त्वं शम्भो भवसि भवभारं च वहसि। Full shloka. वटुर्वा गेही वा यतिरपि जटी वा तदितरो। नरो वा यः कश्चित् भवतु भव किं तेन भवति। यदीयं हृत्पद्मं यदि भवदधीनं पशुपते। तदीयस्त्वं शम्भो भवसि भवभारं च वहसि। 12th shloka. गुहायां गेहे वा बहिरपि वने वाद्रिशिखरे जले वा वह्नौ वा वसतु वसतेः किं वद फलं। Full line. जले वा वह्नौ वा कॉमा वसतु वसतेः किं वद फलम्। जले वा वह्नौ वा वसतु वसतेः किं वद फलम्। सदा यस्यैवान्तःकरणमपि शम्भो तव पदे। Full line, no comma here. सदा यस्यैवान्तःकरणमपि शम्भो तव पदे। सदा यस्यैवान्तःकरणमपि शम्भो तव पदे। स्थितं चेद्योगोऽसौ स च परमयोगी स च सुखी। With tune. गुहायां गेहे वा कॉमा बहिरपि वने वाद्रिशिखरे जले वा वह्नौ वा वसतु वसतेः किं वद फलम्। वसतु वसतेः किं वद फलम्। सदा यस्यैवान्तः। करणमपि शम्भो तव पदे। सदा यस्यैवान्तःकरणमपि शम्भो तव पदे। स्थितं चेद्योगोऽसौ। स्थितं चेद्योगोऽसौ। स च परमयोगी स च सुखी। स च परमयोगी स च सुखी। फुल् श्लोक। गुहायां गेहे वा बहिरपि वने वा दृशिखरे जले वा वह्नौ वा वसतु वसतेः किं वद फलम्। सदा यस्यैवान्तःकरणमपि शम्भो तव पदे। स्थितं चेद्योगोऽसौ स च परमयोगी स च सुखी। 13th shloka. Words first. असारे। असारे। संसारे। संसारे। निज भजन दूरे। निज भजन दूरे। जडधिया। जडधिया। भ्रमन्तं। भ्रमन्तं। मामन्धं। मामन्धं। परमकृपया। परमकृपया। पातुमुचितं। पातुमुचितं। फुल् लाइन। भ्रमन्तं मामन्धं कॉमा परमकृपया पातुमुचितं। भ्रमन्तं मामन्धं परमकृपया पातुमुचितं। मदन्यः को। मदन्यः को। दीनः। दीनः। तव। तव। कृपण। कृपण। रक्षाति। रक्षाति। निपुणः। निपुणः। Will join. कृपण रक्षाति निपुणः। कृपण रक्षाति निपुणः। फुल् लाइन। मदन्यः को दीनः कॉमा तव कृपण रक्षाति निपुणः। मदन्यः को दीनः तव कृपण रक्षाति निपुणः। त्वदन्यः। त्वदन्यः। को वा मे। को वा मे। त्रिजगति। त्रिजगति। शरण्यः। शरण्यः। पशुपते। पशुपते। फुल् लाइन। त्वदन्यः को वा मे कॉमा त्रिजगति शरण्यः पशुपते। त्वदन्यः को वा मे त्रिजगति शरण्यः पशुपते। With tune. असारे संसारे। असारे संसारे। निज भजन दूरे जडधिया। निज भजन दूरे जडधिया। भ्रमन्तं मामन्धं। भ्रमन्तं मामन्धं। परमकृपया पातुमुचितं। परमकृपया पातुमुचितं। मदन्यः को दीनः। मदन्यः को दीनः। तव कृपण रक्षाति निपुणः। तव कृपण रक्षाति निपुणः। त्वदन्यः को वा मे। त्वदन्यः को वा मे। त्रिजगति शरण्यः पशुपते। त्रिजगति शरण्यः पशुपते। फुल् श्लोक। असारे संसारे निज भजन दूरे जडधिया भ्रमन्तं मामन्धं परमकृपया पातुमुचितं। मदन्यः को दीनः तव कृपण रक्षाति निपुणः। त्वदन्यः को वा मे त्रिजगति शरण्यः पशुपते। 14th shloka. प्रभुस्त्वं। प्रभुस्त्वं। दीनानां। दीनानां। खलु। खलु। परमबन्धुः। परमबन्धुः। पशुपते। पशुपते। फुल् लाइन। प्रभुस्त्वं दीनानां कॉमा खलु परमबन्धुः पशुपते। प्रभुस्त्वं दीनानां खलु परमबन्धुः पशुपते। प्रमुख्योऽहं। प्रमुख्योऽहं। तेषां। तेषां। अपि। अपि। किमुत। किमुत। बन्धुत्वमनयोः। बन्धुत्वमनयोः। फुल् लाइन। प्रमुख्योऽहं तेषां कॉमा अपि किमुत बन्धुत्वमनयोः। प्रमुख्योऽहं तेषाम् अपि किमुत बन्धुत्वमनयोः। त्वयैव। त्वयैव। क्षन्तव्याः। क्षन्तव्याः। शिव। शिव मदपराधाश्च मदपराधाश्च सकलाः। सकलाः। फुल् लैन्। त्वयैव क्षन्तव्याः कॉमा शिव मदपराधाश्च सकलाः। त्वयैव क्षन्तव्याः शिव मदपराधाश्च सकलाः। प्रयत्नात् कर्तव्यं प्रयत्नात् कर्तव्यं मदवनमियं मदवनमियं बन्धुसरणिः। बन्धुसरणिः। फुल् लैन्। प्रयत्नात् कर्तव्यं कॉमा मदवनमियं बन्धुसरणिः। प्रयत्नात् कर्तव्यं मदवनमियं बन्धुसरणिः। वित् ट्यून्। प्रभुस्त्वं दीनानां प्रभुस्त्वं दीनानां खलु परमबन्धुः पशुपते। खलु परमबन्धुः पशुपते। प्रमुख्योऽहं तेषां प्रमुख्योऽहं तेषाम् अपि किमुत बन्धुत्वमनयोः। अपि किमुत बन्धुत्वमनयोः। त्वयैव क्षन्तव्याः त्वयैव क्षन्तव्याः शिवमदपराधाश्च सकलाः। शिवमदपराधाश्च सकलाः। प्रयत्नात् कर्तव्यं प्रयत्नात् कर्तव्यं मदवनमियं बन्धुसरणिः। मदवनमियं बन्धुसरणिः। फुल् श्लोक। प्रभुस्त्वं दीनानां खलु परमबन्धुः पशुपते। प्रमुख्योऽहं तेषाम् अपि किमुत बन्धुत्वमनयोः। त्वयैव क्षन्तव्याः शिवमदपराधाश्च सकलाः। प्रयत्नात् कर्तव्यं मदवनमियं बन्धुसरणिः। 15th श्लोक। उपेक्षा उपेक्षा नो चेत् किं नो चेत् किं न हरसि न हरसि भवध्यानविमुखां भवध्यानविमुखां दुराशाभूयिष्ठां दुराशाभूयिष्ठां विधिलिपिमशक्तो विधिलिपिमशक्तो यदि भवान् यदि भवान् शिरस्तद्वैधात्रं शिरस्तद्वैधात्रं न खलु न खलु सुवृत्तं सुवृत्तं पशुपते। पशुपते। कथं वा निर्यत्नं निर्यत्नं करनखमुखेनैव करनखमुखेनैव लुलितं लुलितं। उपेक्षा नो चेत् किं उपेक्षा नो चेत् किं न हरसि भवध्यानविमुखां न हरसि भवध्यानविमुखां दुराशाभूयिष्ठां दुराशाभूयिष्ठां विधिलिपिमशक्तो यदि भवान् विधिलिपिमशक्तो यदि भवान् शिरस्तद्वैधात्रं शिरस्तद्वैधात्रं न खलु सुवृत्तं पशुपते। न खलु सुवृत्तं पशुपते। कथं वा निर्यत्नं करनखमुखेनैव लुलितं करनखमुखेनैव लुलितम्। उपेक्षा नो चेत् किं न हरसि भवध्यानविमुखां दुराशाभूयिष्ठां विधिलिपिमशक्तो यदि भवान् शिरस्तद्वैधात्रं न खलु सुवृत्तं पशुपते। कथं वा निर्यत्नं करनखमुखेनैव लुलितम्।